श्रीनारायणाष्टक वात्सल्यादभयप्रदान समयादार्तार्ति निर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तिषु यः मा भैसीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ताविषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदान समयादार्तार्ति निर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः
सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम्
आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्थानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः। प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः। वक्ष्यस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मामातुराम्। इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्थानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता
घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदान समयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तिषु यः मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदान समयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान्
नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा। रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे। क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम्। इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो। दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनम्। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ताविषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः। प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन्। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा। रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे।
क्वासि क्वासि सुयोधनाद्यपहृतां भोरक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ताविषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तिषु यः मा भैसीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं
ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैसीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः
वक्ष्यस्तस्य विदारयन्निजनखैर वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्ष्यस्तस्य विदारयन्निजनखैर वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान्
नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे, भो पाण्डवानां सखे, क्वासि क्वासि सुयोधनाद्यपहृतां, भो रक्ष मामातुराम्। इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं, यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो, ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो, दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं, ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ताविषण्णः शिथिलाश्च भीता, घोरेषु च व्याधिषु वर्तमानः, संकीर्त्य नारायण शब्दमात्रं, विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद्, औदार्यादघशोषणादगणित श्रेयः पदप्रापणात्, सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः। प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः, सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तुमसुरं, तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन्, नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः, सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्, आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा, रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो, ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे, भो पाण्डवानां सखे, क्वासि क्वासि सुयोधनाद्यपहृतां, भो रक्ष मामातुराम्। इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं, यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो, ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो, दृष्ट्वा तत्सममारुरुक्षुरधिकं
मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्ते श्रूयः मा भैसीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणाद् औदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगता मेते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः
सर्वत्र मे दर्शय स्तंभे चैवमिति ब्रुवन्तुमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर् वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भोसुरा रक्ष्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्ते श्रूयः मा भैसीरितिक्तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युतः भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मूर्छितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ताविषण्णः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति।